श्रीमद् भागवतम प्रथम स्कंदः अथ उनविंश अध्यायः सूत उवाच महीपतिस्त्वत तत्कर्म गार्ह्यां विचिन्तन यान्नात्मकृतं सुदूर्मणः अहो मयानी च मनार्यवत् कृतं निरागसि ब्रह्मणि गूढ तेजसि ध्रुवं ततो मे कृतदेव हेलनाद् दूरत्वयं व्यसनं नाति दीर्घात् तदस्तु कामां त्वघनस्कृताय मे यथा न कुर्यां पुनरेव मद्धा अदैव राज्यं बलमृद्धकोशं प्रकोपित ब्रह्मकुलानलो मे दहत्वभद्रस्य पुनर्न मेह भृत् पापीयसिद्धिर्द्विजगदेव गोभ्यः सचिन्तयन्नीथमथा शृणोति यथा मुनेः सुतोक्तो निरृतिस्तक्षकाख्यः स साधु मेनेन चिरेण तक्षका नलं प्रसक्तस्य विरक्तिकारणम् अथो विहाये ममुमं च लोकं विमर्सितौ हेयतया पुरस्तात् कृशाङ्घ्रिसेवामधिमन्यमान उपाविशत् प्राय ममर्त्यनद्यं या वै लसच्छ्रीतुलसी विमिश्रे कृष्णाङ्घिरेण्वाभ्यधिकार्मुनेत्री पुनाति लोकानुभयत्र शेषान् कस्तां न सेवेत मरिष्यमाणः इति व्यवच्छिद्य स पाण्डवेयः प्रायोपवेशं प्रति विष्णुपाद्यां दधौ मुकुन्धाङ्घ्रिमनन्यभावो मुनिव्रतो मुक्तसमस्तसङ्गः तत्रोपजग्मुर्भुवनं पुनाना महानुभावा मुनयः सशिष्यः प्रायेण तीर्थाभिगमोपदेशैः स्वयं हि तीर्थानि पुनन्ति सन्तः अत्रैर्वसिष्ठश्च वनः सरद्वा नरिष्टनेमिर्भिगरङ्गिराश्च परासरो गाधिसूतथु राम उत्यथ्यरिन्द्र प्रमदेद्मुबाहो मेधातिथिर्देवल आर्ष्टिषेणो भारद्वाजो गौतमः पिप्पलादः मैत्रेय और्वः कवश्यः कुम्भयोनिर्द्वैर्पायनो भगवान्नारदश्च अन्ये च देवर्षि ब्रह्मर्षिवर्षा राजर्षिवर्षा अरुणादयश्च नानार्येष प्रवरान् समेता नर्भाच्य राजा शिरसा बवन्दे सुखोपविष्टे तते सुभूयः कृतप्रणामः स्वचिकीर्सितं यत् विज्ञापयामास विविक्तचेता उपस्थितोग्राहभिगृहीतपाणिः राजोवाच अहो वयं धन्यतमा नृपाणां महत्तमानुग्रहणीयशीलः राज्ञां कूलं ब्राह्मणपादशौचाद् दुराद्विशिष्टं बत गर्ह्यकर्म तस्यैव मोघस्य परावरिष्य व्यसक्तचित्तस्य गृहेष्व भीक्ष्मं निर्वेदमूलो द्विजसापरूपो यत्र प्रसक्तो भयमासुधत्ते तमोपयातं प्रतियस्तविप्रा गंगा च देवी धृतचित्तमीशे द्विजोपशिष्टः कः कस्तच्छको वा दशात्वलं गायत विष्णुगाथः पुनश्च भूयाद् भगवत्यनन्ते रतिः प्रसङ्गश्च तदाश्रयेषु महत्सु यां यामुपयामि सृष्टिं मैत्रेस्त सर्वत्र नमो द्विजेभ्यः इति स्म राजाध्यवसाय युक्तः प्राचीनमूलेषु कुशेषु धीरः उदङ्गमुखो दक्षिणकूल आस्ते समुद्रपत्न्यः स्वसूतनस्त्यभारः एवं च तस्मिन् नरदेवदेवे प्रायोपविष्टे दिवि देवसङ्गः प्रशस्य भूमौ व्यकिरन् प्रसूनैर्मुदा मुहुर्दुन्धुभयश्च नेदुः महर्षयो वै समुपागताये प्रशस्य साध्वीत्यनुमोदमानः ऊचुः प्रजानुग्रहशीलसारा यदुत्तमश्लोकगुणाभिरूपं न वा इदं राजर्षिवर्यचित्रं भवत्सु कृष्णं समनुव्रतेषु यद्यासनं राजकिरीटजुष्टं
सद्यो जहुर्भगवत पार्श्वकामः सर्वे वयं तावदिहास्महेद्य कलेवरं यावदसो विहाय लोकं परं विरजस्कं विशोकं यस्य तयं भागवत प्रधानः आश्रुत्य तद्ऋषिगणवचः परिच्छेत् समं मधुच्युदगुरुच्यवलीकम् आभासतेनाभिनन्द्य युक्तान् शुश्रूषमाणाश्चरितानि विष्णुः समागताः सर्वत एव सर्वे वेदा यथा मूर्तिधरस्त्रिपृष्ठे नेहातवामुत्र च कश्चनार्थ ऋते परानुग्रहमात्मशीलम् ततश्च वः पृच्छमिमं विपृच्छे विश्रभ्य विप्रा इति कृत्यतायां सर्वात्मना म्रियमाणैश्च कृत्यं शुद्धं च तत्रामृसताभियुक्तः तत्राभवद्भगवान् व्यासपुत्रो यदृच्छया गामटमानुनपेक्षः अलक्ष्यलिङ्गो निजलाभतुष्टो भूतश्च बालैरवधूतवेषः त्वङ्ग्यष्टवर्यं सुकुमारपाद करोरुबाहं सकपोलगात्रं चार्वायताक्षो न सत्वल्यकर्ण शुभं व्रणं कुम्भसुजातकण्ठं निगूढजत्रुं पृथतुङ्गवक्षस मार्वतनाभिं बलिबलद्दुरं च दिगम्बरं वक्त्रविकीर्णकेशं प्रलम्बबाहुं स्वमरोत्तममाभं श्यामं सदापीक्ष्य वयोङ्गलक्ष्या स्त्रीणां मनोज्ञं रुचिरस्मितेन प्रत्युत्थितास्ते मुनयः स्वसानेभ्यः तल्लक्षणज्ञा अपि गूढवर्चसं शविष्णुरातोत्थिततय आगताय तस्मै सपर्यां शिरसा जहार ततो निवृत्त्या ह्यबुधः स्त्रियोभर्का महासने सोपविवेश पूजितः ससंवृतस्तत्र महान् महीयशां ब्रह्मर्षि राजर्षि देवर्षि सङ्गहे व्यरोचतालं भगवान् यथेन्दुर्ग्रहक्षताराणि करैः परीतः प्रशान्तमासीनमकुण्ठमेधसं मुनिं नृपो भागवतोऽभ्युपेत्य प्रणम्य मूर्ध्न्या वहिता कृताञ्जलिर्नत्वा गिरा सुनितयान्वपृच्छत् परीक्षिदुवाच अहो अद्य वयं ब्रह्मन् सत्सेव्या छत्रबन्धवः कृपयातिथिरूपेण भवद्विस्तीर्थकाकृता येषां संस्मरणात् पुंसां सद्य शुध्यन्ति वै गृहा किं पुनर्दर्शनस्पर्श्य पादशौचासनादिभिः सान्निध्यात्ते महायोगिन् पातकानि महान्त्यपि सद्यो नश्यन्ति वै पुंसां विष्णुरीव सुरेतरः अपि मे भगवान् प्रीतः कृष्णः पाण्डुसुतप्रियः प्रैतेष्वश्रेयपीत्यर्थं तद्गोत्रस्यात्तबान्धवः अन्यथा ते व्यक्तगतेर्दर्शनं नः कथं नृणां नितरां म्रियमाणानां संसिद्धस्य वणीयशः अतः पृच्छामि संसिद्धिं योगिनां परमं गुरुं पुरुषेशेह यत्कार्यं म्रियमाणस्य सर्वथा यच्छ्रोतव्यमथो जप्यं यत्कर्तव्यं नृभिः प्रभो स्मर्तव्यं भजनीयं वा ब्रूहि यद्वा विपर्ययं नूनं भगवतो ब्रह्मन् गृहेषु गृहमेधिनां न लक्षतेभ्यवस्थानमपि गोदहनं कचित् सूत उवाच एवमाभ्यासितः पृष्ठः सराज्ञा श्लक्षया गिरा प्रत्यभ्यासतधर्मज्ञो भगवान् बादरायणिः इति श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसाहस्र्यां पारमहंसासंहितायां प्रथमस्कन्धे शूकागमनं नामैकोनविंशोऽध्यायः।